श्रीगणेशपञ्चरत्नस्तोत्र मुदाकरात्मोदकं सदा विमुक्तिसाधकं कलादरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं न ताशुभाशुनाशकं विनायकम् न तेतरातिभीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जरं न तादिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्रवह्मक्षरम् उपाकरं क्षमाकरं मुदाकरं यस्य मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमारजनं चिरन्तनाक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् रुदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्तनम् महागणेशपञ्जरत्नपादरेण योन्नवं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषता सुसाहितिं सुपुत्रतां समाहितायुरुष्टभूतिमभ्युपैति सोचिरा इति श्री गणेश गणेशपंचरत्नस्तोत्र संपूर्ण श्री, श्री स्वामी समर्थ नमस्कार हा, हे स्तोत्र आणि हा व्हिडिओ तुम्हाला आवडला असल्यास या व्हिडिओला लाईक करा शेअर करा सबस्क्राईब करा आणि कमेंट जरूर करा धन्यवाद